प्रातः स्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकसोऽभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यां मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रत्नाङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्य हेमवलयाङ्गदशोभमानां चापकुसुमेषु शृणुर्दधाना प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वज सुदर्शनलाञ्च नाड्याम् प्रातस्तु वे परशिवां ललितां भवानीं त्रयन्त्यवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निगमवाङ्मनसातिदूरा प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीसाम्भवीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्भिकायः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमत् कृतौ ललितापञ्चकम्